अथ पञ्चमस्कन्धः। प्रियव्रतकथा प्रोक्ता। ब्रह्माज्ञापरिपालनम्। गृहस्थाश्रमसम्प्राप्तिः। नवपुत्रसमुद्भवः। वृषभावतारचरितम्। भरतस्य समुद्भवः। वृषभेणोपदेशश्च तथा जगरवर्णनम्। एणीजन्मप्रसादश्च कीर्तितो भरतस्य हि। अवधूतब्राह्मणत्व सम्प्राप्तिः कथितात्र हि। काळेरभयसम्प्राप्तिः तत्रान्दोलिकवाहने। तथा रहूगणेनैव संवादः सम्प्रकीर्तितः। भवाटवीवर्णनञ्च तद्दशास्थानवर्णनम्। सिन्धुद्वीपनदीनाञ्च परिमाणं प्रकीर्तितम्। खण्डानां परिमाणञ्च तत्पदीनाञ्च वर्णनम्। तत्र संस्थितमूर्तीनां लोकालोकाचलस्य हि। सूर्यादिग्रहराशीनां गमनं सम्प्रकीर्तितम्। शंशुमारस्य माहात्म्यं नरकाणाञ्च संस्थितिः। भूबिलानाञ्च सर्वेषां शेषस्य च महात्मनः। यातनारौरवादीनां तत्तत्कर्मफलं तथा। चतुर्विंशतिरध्यायाः पञ्चमेऽस्मिन् प्रकीर्तिताः। इति पञ्चमस्कन्धः।